श्वेतामन्दरहसिते सातामध्ये हि वाङ्मनोतीता सीतालोचनपाते स्फीताकुचसीम्नि शाश्वती माता पुरतः कदानु करवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीरसरसपाटीरां पुण्या कापि पुरन्द्री पुङ्खितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमदनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतसुलेखं तटसीमनिकम्पाया स्तरुणिमसर्वस्वमाद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पशरं किमपि नौमि कम्पायाः अद्राक्षमात्तयौवनमभ्युदयं किञ्चिदर्धशशिमौलेः संसृतकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये निलीये सारस्वतपुरुषाकारसाम्राज्ये मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलना मादीयमारुण्यभेदमाकलये उररीकृतकाञ्चीपुरी मुपनिषदरविन्दकुकरमधुधाराम् उन्नम्रप्तनकलसी मुत्सवलहरीमुपास्तवै शम्भोः येणसि सुदीर्घलोचना मेनः परिपन्थि सन्ततं भजताम् एकाम्रनाथजीवितमेवं पददूरमेकमवलम्बे स्वयमानमुखं काञ्ची मयमानं कमपि देवताभेदम् दयमानं वीक्ष्य मुहुर्वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषिकाञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवसितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भं कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दम् कुङ्कुमसोणैर्निचितं कुशलपदं शम्भुसुकृतसंभारैः अङ्कितकचेन केनचिदन्धं कर्णौषधेन कमलानाम् अन्तःपुरेण शम्भो रलं क्रिया कापि कल्प्यते काञ्च्याम् उररीकरोमि सन्तत मूष्मलफालेन लालितं पुंसा उपकम्पमुपचितखेलना मुर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरक मङ्कालङ्कारमेकचूतपतेः आलोके महिकोमला मागमसल्लापसारयाधाढ्यम्
पुञ्जितकरुणमुदञ्चित सिञ्जितमाणिक्यकाञ्चि किमपि काञ्चिपुरे मञ्जुलितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भो लोचनयुगलेन लेख्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैर्मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकं दैर्ममास्तु सारूप्यं वदनारविन्दवक्षो वामाङ्गतटीव संवदीभूता पुरुषत्रित्रिये त्रेधा पुरन्द्रिरूपा त्वमेव कामाक्षी बाधाकरीं भवाब्दे राधाराध्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयाम्यन्तस्य सधर कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठी निलयां वलयाङ्कसुन्दरीमम्बाम् सर्वादिपरमसाधक गुर्वानीताय कामपीठजुषे सर्वाकृतये सोणिम गर्वाय समर्प्यते हृदयम् समया सान्ध्यमयूखै समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किन्नु तादात्म्यम् जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोरम्भः शुभं भ्रमीति शिला कुण्डिनि कुमारि कुटिले चण्डिचराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृति रचिदाकृतिरपि चिदाकृतिरात्मः अनहं तात्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वं शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टच युवतिबिम्बोष्टं कामपरिपन्थिकामिनी कामेश्वरि कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटलं मध्ये शिरोधिवास्तव्यां चण्डकरशक्रकार्मुका चन्द्रसमाभां नमामि कामाक्षी